दशकम् 86 साल्वो भैष्मी विवाहे यदुबलविजितश्चन्द्रचूडात् विमानं विन्दन् सौभं समायी त्वयि वसति कुरून् त्वत्पुरीम् अभ्यभाङ्क्षीत् प्रद्युम्नस्तं निरुन्ध निखिल यदुपटैः न्यग्रहीदुग्रवीर्यं तस्यामात्यं द्युमन्तं व्यजनि च समरः सप्तविंशत्यहान्तः तावत् त्वं रामशाली त्वरितमुपगतः खण्डितप्रायसैन्यं सौभेशं तं न्यरुन्धाः स च किल गदया शार्ङ्गमभ्रंशयत्ते मायातातं व्यहिंसीत् अपि तव पुरतः तत्त्वयापि क्षणार्धं नाज्ञाहीत्याहुरेके तदिदमवमतं व्यास एवन्यषेदीत् क्षिप्त्वा सौभं गदाचूर्णितमुदगणितौ मंक्षुसाल्वेऽपि चक्रे नोत्कृत्ये दण्डवक्त्रः प्रसवमभिपदन् अभ्यमुञ्जद्गदां ते कौमोदग्याहतोऽसौ अपि सुहृदनिधिः चैद्यवत् प्रापदैक्यं सर्वेषां येष पूर्वं त्वयि धृतमनसां मोक्षणार्थोऽवतारः त्वय्यायाते तजाते किल कुरु सदसि द्यूतके संयतायाः क्रन्दन्त्या याज्ञसेन्याः सकरुणमकृताः चेलमालामणन्ताम् अण्णान्तप्राप्त सर्वांशज मुनिचकित द्रौपदी चिन्तितोऽथ प्राप्त शाखानमश्नन् मुनिगणमकृताः तृप्तिमन्दं वनान्ते युद्धोद्योगेन्द्रमन्त्रे मिलति सतिवृतः फल्गुणेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दौत्यकृत् पाण्डवार्तं भीष्मद्रोणादिमान्ये तव खलु वचने धिक्कृते कौरवेण व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं क्षोभयित्वा गतो भूः जिष्णोस्त्वं कृष्ण सूतः खलु समरमुखे बन्धुघाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा को वद्यः कोऽत्र हन्ता तदिह वदभियं प्रोज्य मय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयथाः दर्शयन् विश्वरूपं भक्तो तं सेत भीष्मे तव धरणिभरक्षेप कृत्यैकसक्ते नित्यं नित्यं बिबिन्दत्ययुधसमधिकं प्राप्तसादे च पार्थे निःशस्त्रत्वप्रतिज्ञां विजहदरिवरं धारयन् क्रोधशाली वादावन् प्राञ्जलिं तं नदशिरसमतो वीक्ष्य मोदादपागाः युद्धे द्रोणस्य हस्ते स्थिररणभगदत्तेरितं वैष्णवास्त्रं वक्षस्यादत्त चक्रस्थगितरविमगाः प्रार्थय सिन्धुराजं नागास्त्रे कर्णमुक्ते क्षितिमवनमय
केवलं कृत्तमौलिं तत्रापि पार्थं किमिव न हि भवान् पाण्डवानाम् अकार्षीत् युद्धादौ तीर्थगामी सकलु हलधरो नैमिषक्षेत्रमृच्छे अभ्रत्युत्तायि सूतक्षयकृततसुतं तत्पते कल्पयित्वा यज्ञग्नं बल्वलं पर्वणि परिदलय स्नाततीर्थोरणान्ते सम्प्राप्तो भीमदुर्योधनरणमसमं वीक्ष्य यादपुरीं ते संसुप्तद्रौपदेय क्षपणहदनीयं द्रौणिमेत्यत्वदुक्त्या तन्मुक्तं ब्राह्ममस्त्रं समहृदविजयो मौलिरत्नं च जक्रे उच्चित्यै पाण्डवानां पुनरपि च विशेत् उत्तरा गर्भमस्त्रे रक्षन् अङ्कुष्टमात्रः किल जठरमगाः चक्रपाणिर्विभो त्वं धर्मौघं धर्मसूनोः अभिदददखिलं चन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कल ब्रह्मभूयं संयाज्यात्श्वमेधैः त्रिपिरतिमहितैः धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात् श्रीहरये नमः।